ओम नमः श्रुतिभ्यः श्रुतिविद्या संप्रदायकर्तृभ्यः श्रुतिऋषिभ्यो नमो गुरुभ्यः प्रणामाः। अहं विष्णुपारिकः वेददीपभाष्यस्य वैशिष्ट्यं विचारयामि। महिधराचार्यः षोडशशताब्दौ शुक्लयजुर्वेदस्य माध्यन्दिनसंहितायाः उपरि वेददीपनामकं भाष्यं विरचितवान्। अयं च भाष्यकारः ब्राह्मणवंशजः काशीवासी भवति। अनेन महिधराचार्येण आदौ स्वकीये भाष्यारम्भे भूमिकायां स्वाध्यायोऽध्येतव्यः इति स्वाध्यायप्रतिपादिकां श्रुतिमुद्धृत्य अर्थम् एवं ब्रवीति। तच्च स्वशाखाध्ययनम् अस्ति। स्वाध्यायोऽध्येतव्य अत्र स्वशाखायाः अध्ययनं विहितम् अस्ति। तत्र इतोपि अग्रे प्रतिपादयति तच्च अध्ययनं कीदृशं भवेत्। विनियोग अर्थ ऋषि देवता छन्दो ज्ञानपुरस्सरं तत् अध्ययनं भवेत्, तत् अध्ययनं विधेयम् इति। अनेन किं ज्ञायते, प्रत्येकस्य मन्त्रस्य ऋषि देवता छन्दसान् विनियोगस्य तत्र सर्वेषां तत्र उपादेयता अस्ति अर्थज्ञानाय अपि। कात्यायन सर्वानुक्रमसूत्रे कात्यायनाचार्यः एवं प्रतिपादयति एतेषां ऋषिदेवता छन्दसां विषये। एतानि अविज्ञाय यः अधीते अनुब्रूते जपति जुहोति यजते याजयते तस्य ब्रह्म निर्वीर्यं भवति। एवं अथ विज्ञाय यः अधीते अनुब्रूते जपति जुहोति यजते याजयते तस्य ब्रह्म वीर्यवत्तरं भवति। तत् जपित्वा हुत्वेष्ट्वा तत्फलेन युज्यते। एवं तत्र यः एवं एतानि ऋषिदेवता छन्दांसि विज्ञाय यः अध्ययनं करोति तत् अर्थावलोकनं कृत्वा अर्थं ज्ञात्वा अध्ययनं करोति तस्य फलं प्रदर्शितं। ये अविज्ञाय अध्ययनं कुर्वन्ति तेषां तत्र जडत्वता आयाति इति प्रतिपादितमस्ति। स्थाणुं वार्चति इत्यपि उक्तम्। एवं अतः ऋषिदेवता छन्दसां तत्र नियोजनं कृतम् अस्ति। तत्र प्रत्येकस्य मन्त्रस्य आदौ विनियोगस्यापि नियोजनं कृतं। तत्र साक्षात् कात्यायन श्रौतसूत्रस्य सूत्रम् एव उल्लिखति। अत्र सूत्रस्य कात्यायन श्रौतसूत्रस्य सूत्रं न उल्लिखति चेत् अर्थावबोधः अस्माभिः नैव कर्तुं शक्यते। अतः अतीव उपादेयता अस्ति कात्यायन श्रौतसूत्रस्य तत्र कल्पशास्त्रस्य वेदार्थज्ञाने। तत्र याज्ञवल्क्याचार्येण तत्र शिक्षायाम् उपदिष्टम् अस्ति ज्ञातव्यश्च तथैवार्थो वेदानां कर्मसिद्धये। वेदानां तथैव इत्युक्ते यथा स्वरादीनाम् उदात्तानुदात्तस्वरितानां यथा आवश्यकता अस्ति तथैव कर्मसिद्ध्यर्थं ज्ञातव्यः वेदार्थः। अतः कर्मसिद्ध्यर्थं कर्म इत्युक्ते अग्निहोत्रादि कर्म। तत्र श्रौतकर्म ज्ञातुं वेदानाम् अर्थः अपि ज्ञातव्यः इति अवगच्छति। अपरं वेदा हि यज्ञार्थम् अभिप्रवृत्ताः इति स्पष्टमस्ति। तत्र वेदे यागानाम् एव उपदेशः अस्ति। परस्परं तत्र सन्दर्भः अस्ति, परस्परमन्त्राणां तत्र सम्बद्धता अस्ति। अतः ज्ञायते तत्र यागानां तत्र उपदेशः अस्ति। तत्र परमात्मनः विषये आत्मज्ञानस्य विषये तु तत्र 40 अध्याये तत्र उक्तमस्ति। 39 अध्यायेषु तु कर्मणः उपदेशः अस्ति। कर्मणः अतीव अधिकतरः उपदेशः अस्ति। अग्रे कर्मणः एव तत्र तन्मन्त्राणां व्याख्यानग्रन्थो ब्राह्मणग्रन्थः भवति। नाम प्रमुखं भाष्यं तु ब्राह्मणमेव भवति। ब्राह्मणे सर्वविधविवरणं मिलति सोपपत्तिकम्। किमर्थम् इदं कर्म कर्तव्यं, किं प्रयोजनं, को हेतुः, तत्सर्वं हेतुर्निर्वचनं निंदा प्रशंसा संशयो विधि परक्रिया पुराकल्पो व्यवधारणकल्पना उपमानं दशैते तु विधयो ब्राह्मणस्य वेति। शबरस्वामिनापि ब्राह्मणस्य दशविधलक्षणम् उक्तं, दशविधव्याख्यानमस्ति ब्राह्मणस्य। अस्तु, अत्र एकं मन्त्रं तत्र वैशिष्ट्यं प्रतिपादयितुम् अहम् उच्चारयामि। तस्य अर्थं महिधराचार्येण कथं कृतम् अस्ति तत्र विचारयामि।
ओम अगने व्रातापाते व्राताञ्चारिख्यामि तत्साके यन्तन्मेराध्यताम् इदमहमनृतात् सत्यमुपैमि। अत्र मैत्राचार्यः भाष्यं कुर्वन् अस्य मन्त्रस्य विनियोगं तत्र उल्लिखति, कात्याश्रौतसूत्रम् उल्लिखति। अपरेणाह्वनीयं प्राङ् तिष्ठन् अग्निमीक्षमाणः अपः उपस्पृश्य व्रतमुपैत्यग्ने व्रतपत इदमहमिति वा। नाम अत्र सूत्रेण एव स्पष्टमस्ति, अतः भाष्यकारेण तत्र सुगमतत्वात् नैव भाष्यं कृतमस्ति अस्य सूत्रस्य। प्रत्येकस्य मन्त्रस्य तत्र विनियोगम् उल्लिखति, यत्र सूत्रार्थः स्पष्टः न भवति तत्र सूत्रार्थम् उल्लिखति। अग्रे ऋषि देवता छन्दांसि अपि तत्र लिखति तत्तत् मन्त्रस्य। अत्र तु आदौ एव प्रथमे मन्त्रे उक्तम् अस्ति दर्शपौर्णमासीय मन्त्राणां तत्र परमेष्ठी प्रजापतिः ऋषिः अस्ति, प्रजापतिर्देवता अस्ति, अतः नैव तत्र अत्र उक्तमस्ति तद् यजुश्छन्दः अपि अस्ति अत्र। अतः कुत्रचित् पिङ्गलछन्दानुसारेण तत्र देवी गायत्री इति अपि तत्र बोधयति छन्दांसि तत्र। एवं अग्रे भाष्यं करोति, कथं करोति अत्र अग्ने व्रतपते, हे अग्ने व्रतपते, व्रतस्य अनुष्ठेयमानस्य कर्मणः पते पालक, हे अग्ने व्रतं चरिष्यामि, यागरूपकर्म अनुष्ठास्यामि, आचरिष्यामि। तत् शकेयं तत् कर्म कर्तुम् अहं शक्तः भूयासं त्वत्प्रसादात्, तत् मे राध्यतां, तत् मदीयं कर्म सिद्ध्यताम्, तत् मदीयं कर्म फलपर्यन्तं सिद्ध्यतु इत्यर्थः। एवं तत्र भाष्यं करोति। अत्र शकेयम् इति पदम् अस्ति, वैदिकः प्रयोगः अस्ति, छान्दसः प्रयोगः। अत्र वैयाकरणप्रक्रियया अत्र सुष्ठु स्पष्टयति अतीव संक्षेपेण। कथम् इत्युक्ते अत्र आशीर्लिङ्गी आसुट् प्रत्ययः अस्ति, शकेयमिति आशीर्लिङ्गः प्रयोगः। अत्र अतो येयः इति सूत्रेण गुणः भवति। अनन्तरम् आशीर्लिङ्ग्यासुट् इत्यनेन आसुट् प्रत्ययः, अनन्तरम् आशीर्लिङ्ग्याशिष्यम् इति सूत्रेण आसुट् प्रत्ययः, अतो येयः इत्यनेन गुणः। एवं तत्र संक्षिप्य प्रक्रियां प्रदर्शयति। अनन्तरम् अग्निर्वै देवानां व्रतपतिः इति अत्र व्रतपतिशब्दः आगतः। व्रतपतिशब्दस्य ब्राह्मणे किं निर्वचनमस्ति तदपि अत्र उद्धरति। अग्निः एव देवतानां व्रतस्य पतिः अस्ति, व्रतस्य पालकः अस्ति। एवं अत्र संहितायां भाष्यं करोति। अस्य यजुषः एवं भाष्यम् अस्ति। ब्राह्मणे एव अस्य यजुषः कथं तत्र विवरणम् अस्ति तदेकं पश्यामि। ओम सोऽग्निमेवाभीक्षामाणो व्रतमुपैत्यग्ने व्रतापाते व्रतञ्चारिख्यामि तच्छाकेयन्तन्मेराध्यातामित्यग्निर्वै देवानां व्रतापातिस्तस्मा एवैतत्प्राह व्रतञ्चारिख्यामि तच्छाकेयन्तन्मेराध्यातामिति नात्र तिरोहितमिवास्ति इति अत्र ब्राह्मणमन्त्रः एवम्। अत्र सोऽग्निमेवाभीक्षामणो व्रतमुपैति इति विधिवाक्यमस्ति, समन्त्रकं विधिवाक्यमस्ति अग्ने व्रतपति इत्यनेन। अत्र सः यजमानः अग्निम् एव आभिमुख्येन ईक्षमाणः सन् व्रतग्रहणं करोति इति। अग्रे किम् उक्तम्? अग्रे उक्तमस्ति व्रतमन्त्रः उपदिष्टः अस्ति। मन्त्रे अर्थम् एवं ब्रवीति। तत्र व्रतपतिशब्दः आगतः। व्रतपतिशब्दस्य को अर्थः इति जिज्ञासा भवति। इदानीं ब्राह्मणेन निर्वचनं क्रियते अग्निर्वै देवानां व्रतपतिः। अग्निः एव देवतानां व्रतपतिः अस्ति, व्रतस्य पालकः अस्ति। अतः अग्निमेव तस्मै प्राह। तस्मै कस्मै? तस्मै अग्ने एव प्रब्रवीति। किं प्रब्रवीति? व्रतञ्चरिष्यामि इति प्रब्रवीति। तत् शकेयं तद्मे राध्यतां, न अत्र तिरोहितम् इव अस्ति, न अत्र अविस्पष्टार्थमस्ति इति ब्राह्मणेन तत्र उपदिष्टमस्ति। अस्तु, केवलं तावदेव नैव, अयं भाष्यकारः इतिहासपुराणाभ्यामपि तत्र अनुरोधेन भाष्यं करोति, तथा षडङ्गानुरोधेन भाष्यं करोति। तत्र सर्वं समग्रम् अवलोक्य भाष्यं करोति। अतः एव अस्य प्रामाणिकं भाष्यम् अस्ति, यथार्थं भाष्यम् अस्ति, अतीव सुष्ठु भाष्यम् अस्ति, अतीव सरलं भाष्यम् अस्ति। नाम्ना एव वेददीपः, विलोक्यो वेददीपो यं बुद्धिमद्भिर्द्विजोत्तमः इति। वेददीपः साक्षात् वेदस्य दीपः अस्ति एव, वेदस्य नाम अर्थं प्रकाशयति। भवतु।
इतोपि तत्र इतिहासपुराणाभ्यां कथं तत्र आधारं स्वीकरोति इति अत्र अतीव समयाभावात् मया तत्र स्थालीपुलाकन्यायेन सर्वे विषयाः प्रस्तुताः। अस्तु, तावदेकम् इतोपि प्रस्तौमि। तत्र मूर्तिविषये तत्र उक्तम् अस्ति। तत्र ईशयत्वा अत्र पलाशशाखा कथं भवति, अत्र अधिष्ठाता देवता अस्ति। तत्र यथा मूर्तिषु अस्माभिः पूजा क्रियते तद्वत् अत्रापि तत्र पलाशादि तत्र द्रव्येषु तत्र हविषु पात्रेषु तत्रापि तत्तद् देवता अस्ति। तत्र हे पलाशशाखे त्वां वृष्ट्यर्थं छिनद्मि। अत्र पलाशशाखा तु अचेतना अस्ति, अचेतनायां कथं सम्बोधनं क्रियते? अतः तत्र अधिष्ठात्री देवता वर्तते, तत्र अभिमानी देवता वर्तते। अतः तत्र देवतात्वम् अस्ति। एवं तत्र इतिहासस्य महाभारतस्यापि तत्र तत् आवश्यकतानुगुणं तत्र सन्दर्भानुगुणं भाष्यं विलिखति। अतः अस्ति इदम् अतीव प्रामाणिकं भाष्यम् इति अतिविस्तरात् विरम्यते। प्रणामः। हरिः ओम्। धन्यवादः आचार्यः।